ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं प्रातुष्यन् वरद पुरः परेण धाम्ना प्रातुष्यन् वरद पुरः परेण धाम्ना हे देवा दितिज कुलैर्विधाय सन्धिं हे देवा दितिज कुलैर्विधाय सन्धिं पीयूषं परिमथ तेति पर्यशास्त्वं पीयूषं परिमथ तेति पर्यशास्त्वं. Now let us repeat again. ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं प्रातुष्यन् वरद पुरः परेण धाम्ना प्रातुष्यन् वरद पुरः परेण धाम्ना हे देवा दितिज कुलैर्विधाय सन्धिं हे देवा दितिज कुलैर्विधाय सन्धिं पीयूषं परिमथ तेति पर्यशास्त्वं पीयूषं परिमथ तेति पर्यशास्त्वं. Now we will sing 2 lines together, okay? ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं प्रातुष्यन् वरद पुरः परेण धाम्ना ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं प्रातुष्यन् वरद पुरः परेण धाम्ना हे देवा दितिज कुलैर्विधाय सन्धिं पीयूषं परिमथ तेति पर्यशास्त्वं हे देवा दितिज कुलैर्विधाय सन्धिं पीयूषं परिमथ तेति पर्यशास्त्वं. Now let us repeat 2 lines together again. ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं प्रातुष्यन् वरद पुरः परेण धाम्ना ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं प्रातुष्यन् वरद पुरः परेण धाम्ना हे देवा दितिज कुलैर्विधाय सन्धिं पीयूषं परिमथ तेति पर्यशास्त्वं हे देवा दितिज कुलैर्विधाय सन्धिं पीयूषं परिमथ तेति पर्यशास्त्वं. Now let us sing the full sloka slowly. ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं प्रातुष्यन् वरद पुरः परेण धाम्ना हे देवा दितिज कुलैर्विधाय सन्धिं पीयूषं परिमथ तेति पर्यशास्त्वं. Now let us repeat the full sloka slowly. ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं प्रातुष्यन् वरद पुरः परेण धाम्ना हे देवा दितिज कुलैर्विधाय सन्धिं पीयूषं परिमथ तेति पर्यशास्त्वं. Now let us learn how to sing in the Parayanams.
This version will be a little bit faster, okay? ब्रह्माद्यैः स्तुतमहिमा चिरं तदानीं प्रातुष्यन् वरदपुरः परेण धाम्ना हे देवा दितिचकुलैर्विधाय सन्धिं पीयूषं परिमथ तेति पर्यशास्त्वम् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द कृष्ण गुरुवायूरप्पा चरणम्.